श्री हरये नमः श्री श्री हरये नमः गोपिका जीवन स्मरणम् श्री हरये नमः गोपिका जीवन स्मरणम् नारद उवाच भक्ति योगस्य तत्सर्वम् अन्तराजतजाद्भगः मन्यमानो हृषीकेशं स्मयमान उवाच प्रह्लाद उवाच मामां प्रलोभयोत्पत्त्या आसक्तं कामेषु तैर्वरैः तत्सङ्गभीतो निर्विण्णो मुमुक्षुस्त्वामुपाश्रितः वृत्तिलक्षणजिज्ञासुः भक्तं कामेष्वचोदयत् भवान् संसारबीजेषु हृदयग्रन्थिषु प्रभो नान्यथा ते किल गुरो घटेत करुणात्मनः यस्त आशिष आशास्ते न स भृत्यगा स वै वणिक् आशासानो न वै भृत्यगा स्वामिन् स्वामिन्याशिषगात्मनः न स्वामी भृत्यत स्वाम्यमिच्छन् यो राति चाशिषः अहम् त्वकामः त्वद्भक्तः त्वम् स्वामी अनपाश्रयः नान्यतेह अवयोः अर्थः राजसेवकयोरिवे यदि राशीश मे कामानुवरांस्त्वम् वरदर्षभ कामानाम् कृतशम् हृद्यसंरोगम् भवतस्तु वृणेवरम् इन्द्रियाणि मनःप्राण आत्मा धर्मो धृतिर्यतिः धृतिर्मतिः ह्रीश्रीस्तेजस्मृतिः सत्यम् यस्य नश्यन्ति जन्मना विमुञ्चति यदा कामानि मानवो मनसि स्थितानि तर्ह्येव पुण्डरीकाक्ष भगवत्वाय कल्पते नमो भगवते तुभ्यम् पुरुषाय महात्मने हरजे अद्भुत सिंहाय ब्रह्मणे परमात्मने नृसिंह उवाचे नैकान्तिनो मे नगि जाप्तिकाशिषः आशासते मूत्रतजे भवद्विधाः अथापि मन्वन्तरमे च तत्रे दैत्येश्वराणाम् मनुपुंक्षभोगानि कथामदीयाः दुषमानः प्रियास्त्वम् आवेश्य मामात्मनि सन्तमेकम् सर्वेषु भूतेषु अधियज्ञमीशम् यजस्वयोगेन च कर्म हिन्वल्ने भोगेन पुण्यम् कुशलेन पापम् कलेः कलेवरम् कालजवेन हित्वा कीर्तिम् विशुद्धाम् सुरलोकगीताम् विताजे मामेष्यसि मुक्तबन्धः यजेतते कीर्तयेन्मह्यम् त्वया गीतमिदम् हरः त्वाम् च माम् च स्मरन् काले कर्मबन्धात्र मुच्यते प्रह्लाद उवाचे वरम् वरज एतप्ते वरदेशान् महेश्वर यदनिन्दत्पिता मे त्वाम् महाविद्वान् तेजगैश्वरम् विद्धामर्षाशिरः साक्षात् सर्वलोकगुरुम् प्रभुम् भ्रातृकेति मृषादृष्टिः त्वद्भक्ते मयि चाघवान् तस्मात् पिता मे पूजेत दुरम् ताद् दुस्तराद् अघात् पूदस्ते अपाङ्गसंदृष्टः तदा कृपणवत्सला श्रीभगवानुवाचे त्रिसप्तभिः पिता पूतः पितृभिः सहतेन घ यत्साधोऽस्य गृहे जातो भवान् वै कुलपावनः यत्र यत्र च मद्भक्ताः प्रशान्ताः समदर्शिनः साधवः समुदाचाराः ते पूयम् च पिकेकटाः सर्वात्मना निहिंसन्ति भूतग्रामेषु किञ्चने उच्चावतेषु दैत्येन्द्रमद्भावेन गतस्पृगाः भवन्ति पुरुषा लोके मद्भक्तास्तामनुव्रताः भवान् मे खलु भक्तानाम् सर्वेषाम् प्रतिरूपधृक् कुरु त्वम् प्रेतकार्याणि पितुः भूतस्य संवसक मदङ्गस्पर्शनेनाङ्गलोकान्यास्यति सुप्रजाः पितृञ्जस्थानमातिष्ठ यथोक्तम् ब्रह्मवादिभिः मय्यावेश्य मनस्ताते कुरु कर्माणि मत्परः नारद उवाच प्रह्लादोऽपि तथा चक्रे पितुर्न् यत्साम्परायिकम् यथाह भगवान् राजन् अभिषिक्तो द्विजोत्तरैः प्रसादसुमुखम् दृष्ट्वा ब्रह्मा नरहरिम् हरिम् स्तुत्वा वाग्भिः पवित्राभिः प्रागदेवाधिविन्वृतः ब्रह्मोवाचे देवदेवाखिलाध्यक्षे भूतभावनपूर्वजा दृष्ट्या ते निगतः पापकालोकसन्तापनोऽसुरः योऽसौ लब्धवरोमप्तः नवद्यो मम दृष्टि मम सृष्टिभिः तपोयोगबलोन्नद्धः समस्तनिगमानहन् दृष्ट्या च धनयः साधुः महाभागवतोद्भगः
तया विमोचितो मृत्योः दृष्ट्या त्वां समितोऽधुना एतद्वपुस्ते भगवन् ध्यायतः प्रगतात्मनः सर्वतो गोत्रसन्त्रासान् मृत्योरपि जिघांसतः नृसिंहगुमाचे मैवं वरोऽसुराणां ते प्रदेयः पद्मसन्धवाद् वरः क्रूरनिसर्गाणाम् अहीनाम् अमृतं यथा नारद उवाचे इत्युक्त्वा भगवान् राजन् तत्रैवां दर्दधे हरिः अदृश्यः सर्वभूतानां पूजितः परमेष्ठिना ततः संपूज्य शिरसा ववन्दे परमेष्ठिनम् भवं प्रजापतीन् देवान् प्रह्लादो भगवत्कलाः ततः काव्यादिभिः सार्धं मुनिभिः कमलासनः दैत्यानां दानवानां च प्रह्लादम् अकरोत्पतिम् प्रतिनिन्द्य ततो देवः प्रयुज्ये परमाशिषः स्वधामानि गजूराजन्ने ब्रह्माद्याः प्रतिपूजिताः एवं तौ पार्षदौ विष्णोः पुत्रत्वं प्रापितौ दितेः हृदि स्थितेन हरिणा वैरभावेन तौ हतौ पुनश्च विप्रसापेन राक्षसौ तौ बभूवधुः कुम्भकर्णवसग्रीवौ हतौ तौ रामविक्रमैः सजानौ युधि निर्भिन्नहृदयौ रामसायकैः तच्चित्तौ जगदुर्देहम् यथा प्राक्तनजन्मनि ताविघातपुनर्जातौ शिशुपालकरुषजौ हरौ वैरानुबन्धेन पश्यतस्ते समीगतुः येन पूर्वकृतः यत्तत् राजानः कृष्णवैरिणः जहृस्तं ते पदात्मानः कीटपेशस्कृतो यथा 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 भगवतो भक्त्या परमजाभिदा नृपाश्चैद्यादयः सात्म्यं हरेस्तच्छिन्तजागयुः आख्यातं सर्वमेतप्ते यन्मान्तं परिवृष्टवान् दमघोषभूतादीनां हरेः सात्म्यम् अभिद्विषाम् एषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतारकथा पुण्यावधो यत्रादिदैत्ययोः प्रह्लादस्यानुचरितं महाभागवतस्य च भक्तिर्ज्ञानं विरक्तिश्च याथात्म्यं चास्य वै हरेः सर्गस्थित्यप्रयेशस्य गुणकर्माणुवर्णनम् परावरेषां स्थानानां कालेन व्यत्ययो महान् धर्मो भागवतानां च भगवान् येन गम्यते आख्यातेऽस्मिन् सवाम्नाथम् आध्यात्मिकमशेषतः यजेतत् पुण्यमाख्यानं विष्णोः वीर्योपबृंवितम् कीर्तये श्रद्धया श्रुत्वा कर्मपाशैर्विमुच्यते एतद्य आदिपुरुषस्य मृगेन्द्रलीलां दैत्येन्द्रयूथभवतं प्रयतः पठेत् दैत्याद्वदश्च च सतां प्रवरस्य पुण्यं श्रुत्वानुभावमघुतोभयमेति लोकम् यूयं त्रिलोके बत भूरिभागाः लोकं पुमानामुनयोभियन्ति येषां गृहानावसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गम् स वा अयं ब्रह्म महद्विमृग्य कैवल्य निर्वाणसुखानुभूतिः प्रियः सुहृद्वः खलु मातुलेयः आत्मार्हणीयो विधिगद्गुरुश्चे न यस्य साक्षाद्भवपद्मजादिभिः रूपं धिया वस्तुतजोपवर्णितम् मौनेन भक्त्योपशमेन पूजितः प्रसीदताम् येषवसात्वताम् पतिः स एष भगवान् राजन् व्यतनोत् विगतम् यशः पुरा रुद्रस्य देवस्य मजेदानन्दमायिना राजोवाचे कस्मिन् कर्मणि देवस्य मजोऽहं जगदीशितुः यथा चोपचिता कीर्तिः कृष्णेनानेन कथ्यताम् नारद उवाचे निर्जिता असुरा देवीः युध्यनेनोपबृंवितैः मायिनां परमाचार्यं वयं शरणमागजुः स निर्माज पुरस्तिस्रो हैमीः रौप्यायसीर्विभुः दुर्लक्ष्यापाय संयोगाः दुर्विदर्क्यपरिच्छदाः ताभिस्ते सुरसेनान्यः लोकां स्त्रीन्सेश्वरान् नृपे स्मरन्तो नाशयां चक्रुः पूर्ववीरमलक्षिताः पदस्तेनेश्वरा लोकाः उपासाब्जेश्वरं दिभो त्राहिनस्तावकां देशे विनष्टां त्रिपुरालयैः अथानुगृह्ये भगवान् माभैष्टेदि सुरां धिभुः शरं धनुषि संधाये
पुरेष्वस्त्रम् व्यमुञ्चते ततोऽग्निवर्णा इषवः उत्पेतवो सूर्यमण्डलात् यथा मयूखसन्दोकाः नादृश्यन्तपुरोजितः तैःस्पृष्टा व्यसवत् सर्वे निपेतुः स्मे पुरौकसः तानानीय महायोगी मयः कूपरसे क्षिपतिः सिद्धामृतरसस्पृष्टाः वज्रसाराः मघौजसः उत्तस्तुर्मेघदलनात् वैद्युताजिव वह्नयः विलोक्य भग्नसङ्कल्पम् विमनस्कम् वृषध्वजम् तदाहजम् भगवान् विष्णुः तत्रोपाजमकल्पयत् वत्सकासी तदा ब्रह्म स्वयं विष्णुरजं हि गौः प्रविश्य त्रिपुरं काले रसकूपम् रसकूपामृतम् यजौ पपौ ते आसुराः अपि पश्यन्तः नन्यषेधम् विमोहिताः तदविज्ञाय महायोगी रसपालानिदम् चगौ स्वयं विशोकः शोकार्तान् स्मरन् दैवगतिम् जताम् देवोऽसुरो नरोऽन्यो वा नेश्वरोऽस्तीति कश्चने आत्मनोऽन्यस्य वादिष्टम् देवे दैवेनोपहितुम् द्वयोः अथासौ शक्तिभिः स्वाभिः शम्भो प्राथमिकम् विधात् धर्मज्ञानविरतिर्धितपोविद्याक्रियादिभिः रथम् सूतम् ध्वजम् वागान् धनुर्वर्मशरादि यत् सन्नब्धो रथमास्ताय शरम् धनुरुपाददे शरम् धनुषिसन्धाय मुहूर्तेऽभिजितीश्वरः ददाह तेन दुर्भेद्याहरोध त्रिपुरो नृपे दिवि दुन्धुभजो नेदुः विमानशतसङ्कुलः देवर्षिपितृसिद्धेशा जयेति कुसुमोत्करैः अवाकिरञ्जगुरुहृष्टः ननृदुश्चाप्सरो गणः एवम् दग्ध्वा पुरस्तिस्रो भगवान् पुरः नृपे ब्रह्मादिभिस्तूयमानः स्वधाम प्रत्यपद्यते एवम् विधान्यस्य हरेः समागजा विडम्बमानस्य नृलोकमाप्तनः वीर्याणि गीतान् ऋषिभिः जगद्गुरोः लोकान् पुराणन्यपदम् वदामि किम् इति श्रीमद्भागवते महापुराणे सप्तमस्कन्धे दशमोऽध्यायः श्रीहरजी